भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवपाठावल्याम् एकत्रिंशः पाठः। एकत्रिंशः अकारान्तः पुल्लिङ्गः, एकत्रिंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनम्। एकत्रिंशः विशेषणं, पाठः विशेष्यः। एकश्च त्रिंशच्च एकत्रिंशत्, एकत्रिंशतां पूरणः एकत्रिंशः। 31वां पाठ। भल्लूकः, भल्लूकः अकारान्तः पुल्लिङ्गः, भल्लूकशब्दः प्रथमा विभक्तिः एकवचनं। भालू। एष भल्लूको वन्यः पशुः। एषः सर्वनामपुल्लिङ्ग, एतत् शब्दः प्रथमा विभक्तिः एकवचनं। भल्लूकः अकारान्तः पुल्लिङ्गः, भल्लूकशब्दः प्रथमा विभक्तिः एकवचनं। वन्यः अकारान्तः पुल्लिङ्गः, वन्यशब्दः प्रथमा विभक्तिः एकवचनं। पशुः उकारान्तः पुल्लिङ्गः, पशुशब्दः प्रथमा विभक्तिः एकवचनम्। एषः विशेषणं, भल्लूकः विशेष्यः। वन्यः विशेषणं, पशुः विशेष्यः। यह भालू जंगली पशु है। भल्लूकस्य कृष्णो वर्णः, स्थूलं च शरीरं विद्यते। भल्लूकस्य अकारान्तः पुल्लिङ्गः, भल्लूकशब्दः षष्ठी विभक्तिः एकवचनं। कृष्णः अकारान्तः पुल्लिङ्गः, कृष्णशब्दः प्रथमा विभक्तिः एकवचनं। वर्णः अकारान्तः पुल्लिङ्गः, वर्णशब्दः प्रथमा विभक्तिः एकवचनं। स्थूलम् अकारान्तः नपुंसकलिङ्गः, स्थूलशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः शरीरम् अकारान्तः नपुंसकलिङ्गः, शरीरशब्दः प्रथमा विभक्तिः एकवचनं। विद्यते विदसत्तायां धातुः, लट् लकार प्रथमपुरुषः एकवचनं। कृष्णः विशेषणं, वर्णः विशेष्यः। स्थूलं विशेषणं, शरीरं विशेष्यः। भालू का रंग काला और शरीर मोटा है। दीर्घाः कठिनाश्च केशाः अस्य शरीरम् आच्छादयन्ति। दीर्घाः अकारान्तः पुल्लिङ्गः, दीर्घशब्दः प्रथमा विभक्तिः बहुवचनं। कठिनाः अकारान्तः पुल्लिङ्गः, कठिनशब्दः प्रथमा विभक्तिः बहुवचनं। च अव्ययः। केशाः अकारान्तः पुल्लिङ्गः, केशशब्दः प्रथमा विभक्तिः बहुवचनम्। अस्य सर्वनामपुल्लिङ्ग, इदं शब्दः षष्ठी विभक्तिः एकवचनं। शरीरम् अकारान्तः नपुंसकलिङ्ग, शरीरशब्दः द्वितीया विभक्तिः एकवचनम्। आच्छादयन्ति आङ्पूर्वक छद संवरणे धातुः, लट् लकार प्रथमपुरुषः बहुवचनं। दीर्घाः कठिनाः विशेषणे, केशाः विशेष्यः। इसके लंबे और कठोर बाल इसके शरीर को ढकते हैं। अस्य नखराः अपि दीर्घास्तीक्ष्णाश्च सन्ति। अस्य सर्वनामपुल्लिङ्ग, इदं शब्दः षष्ठी विभक्तिः एकवचनं। नखराः अकारान्तः पुल्लिङ्गः, नखरशब्दः प्रथमा विभक्तिः बहुवचनम्। अपि अव्ययः। दीर्घाः अकारान्तः पुल्लिङ्गः, दीर्घशब्दः प्रथमा विभक्तिः बहुवचनं। तीक्ष्णाः अकारान्तः पुल्लिङ्गः, तीक्ष्णशब्दः प्रथमा विभक्तिः बहुवचनं। च अव्ययः। सन्ति असभुवि धातुः, लट् लकार प्रथमपुरुषः बहुवचनम्। दीर्घाः तीक्ष्णाः विशेषणे, नखराः विशेष्यः। इसके नाखून भी लंबे और नुकीले हैं। अयं तैः शरीरं कंडूयति, शत्रुं च कुतकूतयति। अयं सर्वनामपुल्लिङ्ग, इदं शब्दः प्रथमा विभक्तिः एकवचनं। तैः सर्वनामपुल्लिङ्ग, तत् शब्दः तृतीया विभक्तिः बहुवचनं। शरीरम् अकारान्तः नपुंसकलिङ्ग, शरीरशब्दः द्वितीया विभक्तिः एकवचनं। कंडूयति कंडूय गात्रविघर्षणे धातुः, लट् लकार प्रथमपुरुषः एकवचनं। शत्रुम् उकारान्तः पुल्लिङ्गः, शत्रुशब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः। कुतकूतयति कुतकूति धातुः, लट् लकार प्रथमपुरुषः एकवचनं। यह उनके द्वारा शरीर को खुजलाता है और शत्रु को पीड़ित करता है। भल्लूको अरण्ये वसति शीतलायां छायायां विचरति च भक्षणार्थम्। भल्लूकः अकारान्तः पुल्लिङ्गः, भल्लूकशब्दः प्रथमा विभक्तिः एकवचनम्। अरण्ये
अकारान्तः पुल्लिङ्गः अरण्यशब्दः सप्तमी विभक्तिः एकवचनं। वसति वसनिवासे धातुः लट्लकार प्रथमपुरुषः एकवचनं। शीतलायाम् आकारान्तः स्त्रीलिङ्गः शीतला शब्दः सप्तमी विभक्तिः एकवचनं। छायायाम् आकारान्तः स्त्रीलिङ्गः छायाशब्दः सप्तमी विभक्तिः एकवचनं। विचरति विपूर्वक चरगति भक्षणयोः धातुः लट्लकार प्रथमपुरुषः एकवचनं। च अव्ययः भक्षणार्थम् अव्ययः। शीतलायां विशेषणं छायायां विशेष्यः। भालू जंगल में शीतल छाया में रहता है और खाने के लिए घूमता है। अथैकस्मिन् दिने बहवो बालचराः वनं विहर्तुम् अगच्छन्। अथ अव्ययः एकस्मिन् सर्वनाम नपुंसकलिङ्ग एकशब्दः सप्तमी विभक्तिः एकवचनं। दिने अकारान्तः नपुंसकलिङ्ग दिनशब्दः सप्तमी विभक्तिः एकवचनं। बहवः सर्वनाम पुल्लिङ्ग बहुशब्दः प्रथमा विभक्तिः बहुवचनं। बालचराः अकारान्तः पुल्लिङ्गः बालचरशब्दः प्रथमा विभक्तिः बहुवचनं। वनम् अकारान्तः नपुंसकलिङ्ग वनशब्दः द्वितीया विभक्तिः एकवचनं। विहर्तुम् अव्ययः। अगच्छन् गम्लरि गतौ धातुः लङ्लकार प्रथमपुरुषः बहुवचनम्। एकस्मिन् विशेषणं दिने विशेष्यः। बहवः विशेषणं बालचराः विशेष्यः। किसी दिन बहुत सारे बालक वन घूमने गए। कस्यचित् वृक्षस्य शीतलायां छायायाम् उपविश्य ते क्रीडाः आरभन्त। कस्यचित् अव्ययः वृक्षस्य अकारान्तः पुल्लिङ्गः वृक्षशब्दः षष्ठी विभक्तिः एकवचनं। शीतलायाम् आकारान्तः स्त्रीलिङ्गः शीतला शब्दः सप्तमी विभक्तिः एकवचनं। छायायाम् आकारान्तः स्त्रीलिङ्गः छायाशब्दः सप्तमी विभक्तिः एकवचनम्। उपविश्य अव्ययः ते सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनं। क्रीडाः आकारान्तः स्त्रीलिङ्गः क्रीडा शब्दः द्वितीया विभक्तिः बहुवचनम्। आरभन्त आङ्पूर्वक रभराभस्य धातुः लङ्लकार प्रथमपुरुषः बहुवचनम्। कस्यचित् विशेषणं वृक्षस्य विशेष्यः। शीतलायां विशेषणं छायायां विशेष्यः। किसी वृक्ष के शीतल छाया में बैठकर वे खेलों को आरंभ किए। कश्चन बालचरः वृक्षमारोहत् वानरवद् अकरोच्च चीत्कारम्। कश्चन अव्ययः बालचरः अकारान्तः पुल्लिङ्गः बालचरशब्दः प्रथमा विभक्तिः एकवचनं। वृक्षम् अकारान्तः पुल्लिङ्गः वृक्षशब्दः द्वितीया विभक्तिः एकवचनम्। आरोहत् रुहबीजजन्मनि प्रादुर्भावे च धातुः आङ्पूर्वक रुहबीजजन्मनि प्रादुर्भावे च धातुः लङ्लकार प्रथमपुरुषः एकवचनं। वानरवत् अव्ययः अकरोत् डुक्रियकरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। च अव्ययः चीत्कारम् अकारान्तः पुल्लिङ्गः चीत्कारशब्दः द्वितीया विभक्तिः एकवचनं। कश्चन विशेषणं बालचरः विशेष्यः। कोई बालक वृक्ष पर चढ़ा और बंदर के समान चीत्कार किया। अन्यः सुदूरमधावत् कस्यचित् गुल्मस्य पृष्ठतः आत्मानम् अगोपयत् सिंहवद् अगर्जत्। अन्यः सर्वनाम पुल्लिङ्ग अन्यत् शब्दः प्रथमा विभक्तिः एकवचनं। सुदूरम् अकारान्तः नपुंसकलिङ्ग सुदूरशब्दः द्वितीया विभक्तिः एकवचनम्। अधावत् धावुगतिशुद्ध्योः धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कस्यचित् अव्ययः गुल्मस्य अकारान्तः पुल्लिङ्गः गुल्मशब्दः षष्ठी विभक्तिः एकवचनं। पृष्ठतः अव्ययः आत्मानं नकारान्तः पुल्लिङ्गः आत्मन् शब्दः द्वितीया विभक्तिः एकवचनम्। अगोपयत् गुपगोपने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। सिंहवत् अव्ययः अगर्जत् गर्जशब्दे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। च अव्ययः। दूसरा दूर भागा। किसी झाड़ी के पीछे अपने आप को छुपाया और सिंह के समान गर्जन किया। तृतीयः कोऽपि बालचरः तत्रैव प्लवने नर्तने गायने च चातुर्यं प्रादर्शयत्। तृतीयः अकारान्तः पुल्लिङ्गः तृतीयशब्दः प्रथमा विभक्तिः एकवचनं। कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः बालचरः अकारान्तः पुल्लिङ्गः बालचरशब्दः प्रथमा विभक्तिः एकवचनं। तत्र अव्ययः एव अव्ययः
प्लवने अकारान्तः नपुंसकलिङ्ग प्लवनशब्दः सप्तमी विभक्तिः एकवचनं नर्तने अकारान्तः नपुंसकलिङ्ग नर्तनशब्दः सप्तमी विभक्तिः एकवचनं गायने अकारान्तः नपुंसकलिङ्ग गायनशब्दः सप्तमी विभक्तिः एकवचनं च अव्ययः चातुर्यम् अकारान्तः नपुंसकलिङ्ग चातुर्यशब्दः द्वितीया विभक्तिः एकवचनं प्रादर्शयत् प्रपूर्वक दर्शि धातुः लङ्लकार प्रथमपुरुषः एकवचनं तृतीयः विशेषणं कः विशेषणं बालचरः विशेष्यः तीसरा कोई बालक वहीं कूदने नाचने और गाने में निपुणता का प्रदर्शन किया अपरो अग्निशलाकाः सत्वरं सन्दीप्य अक्षिपत् इतस्ततः अपरः अकारान्तः पुल्लिङ्गः अपरशब्दः प्रथमा विभक्तिः एकवचनम् अग्निशलाकाः आकारान्तः स्त्रीलिङ्गः अग्निशलाका शब्दः द्वितीया विभक्तिः बहुवचनं सत्वरम् अकारान्तः नपुंसकलिङ्गः सत्वरशब्दः प्रथमा विभक्तिः एकवचनं सन्दीप्य अव्ययः अक्षिपत् क्षिपप्रेरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनम् इतस्ततः अव्ययः अग्नेः शलाका अग्निशलाका ताः अग्निशलाकाः दूसरा अग्निशलाकाओं को शीघ्र जलाकर इधर उधर फेंका ताः अग्निशलाकाः तारकावद् आकाशे अस्फुरन् ताः सर्वनाम स्त्रीलिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनम् अग्निशलाकाः आकारान्तः स्त्रीलिङ्गः अग्निशलाका शब्दः प्रथमा विभक्तिः बहुवचनं तारकावत् अव्ययः आकाशे अकारान्तः पुल्लिङ्गः आकाशशब्दः सप्तमी विभक्तिः एकवचनम् अस्फुरन् स्फुरस्फुरणे धातुः लङ्लकार प्रथमपुरुषः बहुवचनम् वे अग्निशलाकाएँ आकाश में तारों के समान फैले अत्रान्तरे पुत्रानुगता काचिन्नारी मार्गेण गच्छन्ती तद्वनं प्राप्ता अत्र अव्ययः अन्तरे अव्ययः पुत्रानुगता आकारान्तः स्त्रीलिङ्गः पुत्रानुगता शब्दः प्रथमा विभक्तिः एकवचनं काचित् अव्ययः नारी ईकारान्तः स्त्रीलिङ्गः नारी शब्दः प्रथमा विभक्तिः एकवचनं मार्गेण अकारान्तः पुल्लिङ्गः मार्गशब्दः तृतीया विभक्तिः एकवचनं गच्छन्ती ईकारान्तः स्त्रीलिङ्गः गच्छन्ती शब्दः प्रथमा विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं वनम् अकारान्तः नपुंसकलिङ्ग वनशब्दः द्वितीया विभक्तिः एकवचनं प्राप्ता आकारान्तः स्त्रीलिङ्गः प्राप्ता शब्दः प्रथमा विभक्तिः एकवचनं पुत्रानुगता विशेषणं नारी विशेष्यः गच्छन्ति प्राप्ता विशेषणे पुत्रम अनुगता पुत्रानुगता इतने में पुत्र के साथ कोई नारी मार्ग से जाती हुई उस वन को प्राप्त हुई किंचित दूरम सा गच्छत किंचित अव्ययः दूरम अकारान्तः नपुंसकलिङ्ग दूरशब्दः द्वितीया विभक्तिः एकवचनं सा सर्वनाम स्त्रीलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनम् अगच्छत् गमलरि गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं वह थोड़ी दूर गई अकस्मात् कोऽपि भल्लूको अभ्यपतत् तस्याः समीपम् अकस्मात् अव्ययः कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः भल्लूकः अकारान्तः पुल्लिङ्गः भल्लूक शब्दः प्रथमा विभक्तिः एकवचनम् अभ्यपतत् अभिपूर्वक पत्रलरि गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं तस्याः सर्वनाम स्त्रीलिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं समीपम् अकारान्तः नपुंसकलिङ्ग समीप शब्दः द्वितीया विभक्तिः एकवचनं कः विशेषणं भल्लूकः विशेष्यः अकस्मात् कोई भालू उसके समीप आया तं दृष्ट्वा सा नारी तस्याः कुमारश्च महता भयेन आक्रोशताम् इतस्ततश्च अधावताम् तं सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं दृष्ट्वा अव्ययः सा सर्वनाम स्त्रीलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं नारी ईकारान्तः स्त्रीलिङ्गः नारी शब्दः प्रथमा विभक्तिः एकवचनं तस्याः
सर्वनाम स्त्रीलिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं कुमारः। अकारान्तः पुल्लिङ्गः कुमारशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। महता तकारान्तः पुल्लिङ्गः महत् शब्दः तृतीया विभक्तिः एकवचनं। भयेन अकारान्तः पुल्लिङ्गः भयशब्दः तृतीया विभक्तिः एकवचनं। आक्रोशतां कृश आह्वाने रोदने च धातुः लङ्लकार प्रथमपुरुषः द्विवचनम्। इतस्ततः अव्ययः च अव्ययः। अधावतां धावुकतिशुद्ध्योः धातुः लङ्लकार प्रथमपुरुषः द्विवचनम्। महता विशेषणं भयेन विशेष्यः। उसको देखकर वह नारी और उसका कुमार बहुत भय से चिल्लाए और इधर उधर भागे। एतत्तयोः संकटं ज्ञात्वा कश्चन बालचरो भल्लूकवद् अनदत्। एतत् सर्वनाम नपुंसकलिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनं तयोः। सर्वनाम पुल्लिंग तत् शब्दः षष्ठी विभक्तिः द्विवचनं। संकटम् अकारान्तः नपुंसकलिंग संकट शब्दः द्वितीया विभक्तिः एकवचनं। ज्ञात्वा अव्ययः कश्चन अव्ययः। बालचरः अकारान्तः पुल्लिङ्गः बालचर शब्दः प्रथमा विभक्तिः एकवचनं। भल्लूकवत् अव्ययः। अनदत् नद अव्यक्ते शब्दे च धातुः लट्लकार प्रथम लङ्लकार प्रथमपुरुषः एकवचनम्। एतत् विशेषणं संकटं विशेष्यः। कश्चन विशेषणं बालचरः विशेष्यः। भल्लूक इव भल्लूकवत्। उन दोनों के इस संकट को जानकर कोई बालक भालू के समान चिल्लाया। तम परिचितं शब्दं श्रुत्वा स भल्लूकः तौ पथिकौ परित्यज्य तं बालचरम् अभ्यद्रवत्। तम सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं। परिचितम् अकारान्तः पुल्लिङ्गः परिचित शब्दः द्वितीया विभक्तिः एकवचनं। शब्दम् अकारान्तः पुल्लिङ्गः शब्दशब्दः द्वितीया विभक्तिः एकवचनं। श्रुत्वा अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। भल्लूकः अकारान्तः पुल्लिङ्गः भल्लूकशब्दः प्रथमा विभक्तिः एकवचनं। तौ सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः द्विवचनं। पथिकौ अकारान्तः पुल्लिङ्गः पथिकशब्दः द्वितीया विभक्तिः द्विवचनं। परित्यज्य अव्ययः तं सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनं। बालचरम् अकारान्तः पुल्लिङ्गः बालचरशब्दः द्वितीया विभक्तिः एकवचनम्। अभ्यद्रवत् अभिपूर्वक द्रुगतिस्थैर्ययोः धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। तं विशेषणं परिचितं तं परिचितं विशेषणे शब्दं विशेष्यः। सः विशेषणं भल्लूकः विशेष्यः। तौ विशेषणं पथिकौ विशेष्यः। तं विशेषणं बालचरं विशेष्यः। वह भालू उस परिचित शब्द को सुनकर उन दोनों पथिकों को छोड़कर उस बालक की ओर भागा। यदा सः समीपमागच्छत् तदा अपरो बालचरः तस्य शरीरे सन्दीप्तानाम् अग्निशलाकानां वृष्टिमकरोत्। यदा अव्ययः सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। समीपम् अकारान्तः नपुंसकलिङ्ग समीपशब्दः द्वितीया विभक्तिः एकवचनम्। आगच्छत् आङ्पूर्वक गम्लरि गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं। तदा अव्ययः अपरः अकारान्तः पुल्लिङ्गः अपरशब्दः प्रथमा विभक्तिः एकवचनं। बालचरः अकारान्तः पुल्लिङ्गः बालचरशब्दः प्रथमा विभक्तिः एकवचनं। तस्य सर्वनामपुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। शरीरे अकारान्तः नपुंसकलिङ्ग शरीरशब्दः सप्तमी विभक्तिः एकवचनं। सन्दीप्तानाम् आकारान्तः स्त्रीलिङ्गः सन्दीप्ता शब्दः षष्ठी विभक्तिः बहुवचनम्। अग्निशलाकानाम् आकारान्तः स्त्रीलिङ्गः अग्निशलाका शब्दः षष्ठी विभक्तिः बहुवचनं। वृष्टिम् इकारान्तः स्त्रीलिङ्गः वृष्टिशब्दः द्वितीया विभक्तिः एकवचनम्। अकरोत् डुक्रियकरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। अपरः विशेषणं बालचरः विशेष्यः। सन्दीप्तानां विशेषणम् अग्निशलाकानां विशेष्यः।
जब वह समीप आया तब दूसरा बालक उसके शरीर पर जलते हुए अग्निशलाकाओं की वृष्टि की। ताभिः शलाकाभिः शीघ्रमेव अभवन् प्रज्वलिताः भल्लूकस्य दीर्घाः केशाः। ताभिः शलाकाभिः शीघ्रमेव अभवन् प्रज्वलिताः भल्लूकस्य दीर्घाः केशाः। ताभिः सर्वनाम स्त्रीलिंग तत्शब्दः तृतीया विभक्तिः बहुवचनं। शलाकाभिः आकारान्तः स्त्रीलिंगः शलाका शब्दः तृतीया विभक्तिः बहुवचनं। शीघ्रम् अव्ययः एव अव्ययः अभवन् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। प्रज्वलिताः अकारान्तः पुल्लिङ्गः प्रज्वलितशब्दः प्रथमा विभक्तिः बहुवचनं। भल्लूकस्य अकारान्तः पुल्लिङ्गः भल्लूकशब्दः षष्ठी विभक्तिः एकवचनं। दीर्घाः अकारान्तः पुल्लिङ्गः दीर्घशब्दः प्रथमा विभक्तिः बहुवचनं। केशाः अकारान्तः पुल्लिङ्गः केशशब्दः प्रथमा विभक्तिः बहुवचनं। ताभिः विशेषणं शलाकाभिः विशेष्यः। प्रज्वलिताः दीर्घाः विशेषणे केशाः विशेष्यः। उन शलाकाओं के द्वारा भालू के लंबे केश लंबे बाल शीघ्र ही प्रज्वलित हुए। तेन संत्रस्तः सः पशुर्गुल्मं पलायत। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं। संत्रस्तः अकारान्तः पुल्लिङ्गः संत्रस्तशब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। पशुः उकारान्तः पुल्लिङ्गः पशुशब्दः प्रथमा विभक्तिः एकवचनं। गुल्मम् अकारान्तः पुल्लिङ्गः गुल्मशब्दः द्वितीया विभक्तिः एकवचनं। पलायत परापूर्वक अयगतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं। संत्रस्तः सः विशेषणे पशुः विशेष्यः। उससे पीड़ित वह पशु पेड़ की ओर भागा। तदा ते बालचराः सहसैव उच्चैः अघोषयन्। तदा अव्ययः ते सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः बहुवचनं। बालचराः अकारान्तः पुल्लिङ्गः बालचरशब्दः प्रथमा विभक्तिः बहुवचनं। सहसा अव्ययः एव अव्ययः उच्चैः अव्ययः अघोषयन्। घुषिर्विशब्दने धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। ते विशेषणं बालचराः विशेष्यः। तब वे बालक अकस्मात् ही ऊंचा चिल्लाए। इत्थं तयोः पथिकयोः संकटं निराकृतं तैः बालचरैः। इत्थम् अव्ययः तयोः सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः द्विवचनं। पथिकयोः अकारान्तः पुल्लिंगः पथिकशब्दः षष्ठी विभक्तिः द्विवचनं। संकटम् अकारान्तः नपुंसकलिंग संकटशब्दः प्रथमा विभक्तिः एकवचनं। निराकृतम् अकारान्तः नपुंसकलिंग निराकृतशब्दः प्रथमा विभक्तिः एकवचनं। तैः सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः बहुवचनं। बालचरैः अकारान्तः पुल्लिंगः बालचरशब्दः तृतीया विभक्तिः बहुवचनं। तयोः विशेषणं पथिकयोः विशेष्यः। निराकृतं विशेषणं संकटं विशेष्यः। तैः विशेषणं बालचरैः विशेष्यः। इस प्रकार उन दोनों पथिकों का संकट उन बालकों के द्वारा निराकृत किया गया। अहो प्रत्युत्पन्ना मतिर्बालचराणाम्। अहो अव्ययः प्रत्युत्पन्ना आकारान्तः स्त्रीलिंगः प्रत्युत्पन्ना शब्दः प्रथमा विभक्तिः एकवचनं। मतिः इकारान्तः स्त्रीलिंगः मतिशब्दः प्रथमा विभक्तिः एकवचनं। बालचराणाम् अकारान्तः पुल्लिंगः बालचरशब्दः षष्ठी विभक्तिः बहुवचनं। प्रत्युत्पन्ना विशेषणं मतिः विशेष्यः। ओहो बालकों की प्रत्युत्पन्न मति। अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं। निजः अकारान्तः पुल्लिंगः निजशब्दः प्रथमा विभक्तिः एकवचनं। परः अकारान्तः पुल्लिंगः परशब्दः प्रथमा विभक्तिः एकवचनं। व अव्ययः इति अव्ययः। गणना
आकारान्तः स्त्रीलिङ्गः गणनाशब्दः प्रथमा विभक्तिः एकवचनं लघुचेतसाम्। आकारान्तः पुल्लिङ्गः लघुचेतशब्दः षष्ठी विभक्तिः बहुवचनम् उदारचरितानाम्। आकारान्तः पुल्लिङ्गः उदारचरितशब्दः षष्ठी विभक्तिः बहुवचनं तु अव्ययः वसुधा। आकारान्तः स्त्रीलिङ्गः वसुधाशब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः। कुटुम्बकम् आकारान्तः नपुंसकलिङ्गकुटुम्बकशब्दः प्रथमा विभक्तिः एकवचनं। लघुचेतः यस्य सः लघुचेतः तेषां लघुचेतसाम्। उदारं चरितं यस्य सः उदारचरितः तेषाम् उदारचरितानाम्। वसूनि रत्नानि दधातीति वसुधा। यह मेरा बंधु है, यह उसका बंधु है, ऐसा विचार छोटे मन वालों का होता है। उदार चरितों का तो पृथ्वी ही परिवार है। इति 31 पाठः।